ओम इंद्राय स्वाहा। इदं इंद्राय। ओम सोमाय स्वाहा। इदं सोमाय। ओम अग्नये स्वाहा। इदं अग्नये। ओम सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसेरुहेक्षणं संहारवस्त्रं स्थलकौस्तुभाढ्यं नमामि विष्णु शिरसा चतुर्भुजः। ओम शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शिवाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिः ध्यानगम्यं वन्दे विष्णुभयहरं सर्वलोकैकनाथं। जसा पद्मसमस्तायुकुलपडितटी पद्मपत्रायताक्षीं गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रौत्तर्य लक्ष्मी गजेन्द्रिमणिमयमुकुटैः हेमकुण्डैः नित्यस्था पद्मवस्त्रावस्तनो गृहे सर्वमङ्गलयुक्तं महालक्ष्मीदेव्यै च विद्महे विष्णुवदनाय च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ लक्ष्मीनारायणाय तव चरणारविन्दयुगलयागकुण्डे भक्तिकुसुमाञ्जलि समर्पयामि। निवेदयामि। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं नारायणाय। ॐ लक्ष्मीनारायणाय स्वाहा। इदं लक्ष्मीनारायणाय। ॐ तत् विष्णु परमं पदं सदा पश्यं विष्णुवेदः इदं चक्षुराततः स्वाहा। इदं नारायणाय। ॐ महालक्ष्मीदेव्यै च विद्महे विष्णुपत्न्याय च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। इदं महालक्ष्मीदेव्यै। ॐ लक्ष्मीनारायणाय।